नारायणाय स्वाहा माधवाय स्वाहा गोविंदा विष्णुमस्वाहा त्रिविघ्नवामन श्रीधरा ऋषिकेश पद्मनाभ दामोदर शुद्धि వెనక్కింతో వస్తుంది पद्मनाभ दामोदर शंकरकृष्ण वासुदेव प्रज्ञमात्रपुरुषात्मदाख्य नारसंहस्त इति नारसंहस्त जनार्दन उपेन्द्र जय श्री कृष्णाय नमः उत्तिष्ठन्तो भूतविचाचयाते भंबारिकः ये तेषां हृदयेन ब्रह्म कर्म समारभि చేసుకోండి ओम भुवं स्वः ओम मह ओम जना ओम तभं सत्यं तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् మా పోజ్యోతిరసామృతం బ్రహ్మభూర్భవస్సు మమ అనుకోండి దండం పెట్టండి నమో వా దుర్గక్షేత్రాయ శ్రీ పరమేశ్వరాదీత్యం శుభాభ్యాం శుభే శుభముహూర్తే శ్రీమాష్ణోరాజ్యపుమానస్య ఆద్య బ్రాహ్మణः ద్వితీయవార్ధే శ్వేతవర్గల్పే వైవస్వతం మంత్రే కలిగే బ్రహ్మపాదేజం భౌద్వీపే భక్తవర్షే భక్తకంఠే मेरो दक्षिण दिग्भागे श्रीशैल ईशान्य प्रदेशे नागावलिवेघाव सुवर्णमुखी नदी प्रांगुण्यासनदौ अस्मिन् वर्तमानिनः व्यवहारे चान्द्रमाणिनः स्वस्ति स्त्री विश्वावसुनाम संवत्सरे अयने दक्षिणायने वर्ष ऋतु भाद्रपद मासे शुक्लपक्षे बहुलपक्षे अष्टम्यां वासरः भानुवासरे शुभनक्षत्रे रोहिणी नक्षत्रे शुभयोगे शुभकरणे एवं श्रीमान् गोत्रस्य गुरुगाరు గోత్రం చెప్పండి నౌష్య గోత్రస్య ఎవరు రాటము అందరి వీడియో శాంపుల్ ఆడడం ఎవరు చూడాలి ఈ 11 ఐదు చూడాలి श्री गुरुभ्यो नमः हरि ओम नमस्ते रुद्रमण చెప్పిసారు ఎవరి గోత్రం వాళ్ళు చెప్పండి సహ కుటుంబ క్షేమ స్థైర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య ప్రాప్యర్థం శ్రీ ధర్మార్థ కామ మోక్ష చతుర్విధ ఫల పురుష ప్రాప్యర్థం सकल अरिष्ट निवृत्त्यर्थं सर्वग्रह शांत्यर्थं गृह ग्रहदोष पीड़ा परिहारार्थं जन्म नक्षत्र नाम नक्षत्र ग्रहदोष पीड़ा परिहारार्थं उमा गंगा गौरी समेत संगमेश्वर प्रथम द्वितीय चतुर्थ पंचम षष्ठी सप्तम अष्टम नवम दशम एकादश रुद्राभिषेक फलम करिष्ये स्तुसन्मणि बाहुभ्यां मुदते नमः याते स्वादनमाशुभं बभूव ते धनं शिवासरव्या यातवतया नारद्रं नुडिया याते रुद्र शिवातनोरघोरापापगासनि तयानस्तनवासन्तमय गिरिशन्ताभिषेकसहि यामिषं गिरिशन्तहस्तेः विवृतहस्तवे शिवाङ्गिरिधृताङ्कुरु माहिकं श्रीपुरुषं जगतु शिवेनावधात्वा गिरिसाक्षावधामसिः विधानः सर्वमिच्छगतेष्मगुं सुमनासतु अध्यवोचतति भक्ता प्रथमो दैव्योऽभिषेको अहिंगु सर्वाहाचमय सर्वाचियातु धान्यम् असौव्यस्ताम्र अर्णवतपवृषमङ्गलः याचैमाघुं रुद्राम् अभितो दिक्षुश्रिताम्
अस्रशो वैशाखं न्यडिमहे असव्यो विसर्पतनीलग्रीवो विलोहित उतैनं गोपादृश्यन्न दृष्टैवेनन्दः अवरेशन परिवज्रमस्ते स्वायुधायना दशाय दृष्टवे उपाद्यमो बाहुभ्यां तवदन्मने परितेदन्मनो एतिरस्मार्णक्तु स्पदः अदोयदिस्तवारे अस्मिन् देहितम् ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरांतकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय पिरिज्वलदि सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ओम हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय च रणाय च नमः सिंहाय च पशुपतये च उग्राय च भीमाय च आग्रेवधाय च रेवधाय च नमांत्रे च निये च आच्छेय शिक्षिम आग्रेवधाय च महेश्वराय च नमः शिवाय च रुद्राय च नमः कोल्याय च पार्याय च नमः तृणाय च नमः सोत्रे पठकोंडि सोत्र्याय च दीक्षाय च नमः काक्षाय च रेश्मयाय च वास्तव्याय च वास्तुवाय च ओम अग्ना विष्णु सचोषते मा वर्धन्तु भाण्डीरश पुण्येमराजितं वाजस्समे प्रैतिस्समे दीतिस्समे श्रुतिस्समे आनञ्चमदीतञ्चमे फलञ्च भोजस्समे आत्मा च मे तनुस्स मे चर्मञ्च भेङ्गानि च मे त्रयोदशञ्च मे सप्तदशञ्च मे नवदशञ्च मे एकदशञ्च मे ओम तत्संयोराहुणीमहि गातं यज्ञाय गातं यज्ञपते दैवी स्वस्तिरस्तु स्वस्तिर्मानसेभ्यो ऊर्ध्वङ्गादवेशजं तन्नाद्भपदे सदुष्पदे ओम सिंहवे च मयो भवे नमः सिंहराय च महेश्वराय च नमः शिवाय च रुद्राय च नमः कोल्याय च भाग्याय च नमः तृणाय नमः सोत्र्याय च दीक्षाय च नमः काक्षाय च रेश्म्याय च वास्तव्याय च वास्तुवाय च ओम अग्ना विष्णु सचोषते मा वर्धन्तु भाङ्गीरश तुमनेवराजितं वाजस्समे प्रैतिस्समे दीतिस्समे श्रुतिस्समे पानञ्चमे अदीतञ्चमे फलञ्च भोजस्समे आत्मा च मे मनोस्समे चर्मञ्च भेङ्गाञ्च मे त्रयोदशञ्च मे सप्तदशञ्च मे नवदशञ्च मे एकदशञ्च मे ओम तत्संयोराहुणीमहि गातं यज्ञाय गातं यज्ञपते दैवी स्वस्तिरस्तु स्वस्तिर्मानसेभ्यो चतुष्पदे ओम शांति शांति सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपाद सभोगं विश्वतो वृत्वान् अत्यदिष्टदशां फलं वेदं यद्भूत च रुद्राय च नमः ताम्राय च रणाय च नमः सिंहाय च पशुपतये च उग्राय च भीमाय च आग्रेवधाय च दूरेवधाय च కొబ్బరికాయలందరూ పంచి ఒక్కొక్కటి ఇస్తే నేను కొట్టేసి అందరికి ఇచ్చి आग्रेवधाय च दूरेवधाय च नमांत्रे च अनिये च नमोक्षेभ्यो भक्तुలు పట్టుకొని నాకు ఇచ్చాను వృక్షేభ్యో హరికేశేభ్యో నమస్కార అడిచాను जोषजे मा वर्धन्तु भाण्डीरश तुमनेवराजितं वाजस्तमे प्रैतिस्समे दीतिस्समे श्रुतिस्समे आनन्दमे शीतन्तमे फलञ्च भोजस्तमे आत्मातमे तनुस्समे कर्मञ्च भेङ्गानितमे त्रयोदशन्तमे सप्तदशन्तमे नवदशन्तमे एकदशन्तमे ओम तत्संयोराहुणीमहि गातं नमः काक्षाय च रेश्म्याय च वास्तव्याय च वास्तुवाय च ओम अग्ना विष्णु सचोषते मा वर्धन्तु भाण्डीरश तुमनेवराजितं वाजस्समे प्रैतिस्समे दीतिस्समे श्रुतिस्समे पानञ्चमदीतञ्चमे फलञ्च भोजस्समे आत्मा च मे तनुस्स मे शर्मञ्च मेऽङ्गानि च मे त्रयोदशञ्च मे सप्तदशञ्च मे नवदशञ्च मे एकदशञ्च मे ओम तत्संयोराहुणीमहि गातं यज्ञाय गातं यज्ञपते दैवी स्वस्तिरस्तु स्वस्तिर्मानसेभ्यो ऊर्ध्वङ्गादवेशजं तन्नाद्भपदे चतुष्पदे ओम शान्ति शान्ति सहस्रशीर्षा पुरुष सहस्राक्ष सहस्रपाद सभोगं विश्वतो वृत्वान् अत्यदिष्टदशां फलं श्रीवेदं यद्भूतं यद्भूतं एतावानस्य महिमा मातोऽस्य विश्वभूतानि श्रीकान्तिः ओम हर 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 महादेव शंभो शंकर
तोष